श्रीचन्द्रस्तोत्र ध्यानम् श्वेतांबरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा श्वेतांबरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा श्वेतांबरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं
श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभम् शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभम् शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभम् शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे
गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णं
श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां
सर्वसंपत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा। श्वेतांबरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसंपत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा। श्वेतांबरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसंपत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा। श्वेतांबरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं
वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं
प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं
यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा। श्वेतांबरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम्। आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम्। एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम्। इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा। श्वेतांबरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम्। आग्नेयभागे सरथो दशाश्व चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम्। एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम्। इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा।